ఓం శ్రీరామ రక్షాస్తోత్రము చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం జాత్వా నీలోత్పలశ్యామం రామం రాజీవలోచనం जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासितूनधनुर्बाणपाणिं नक्तं चरान्तकं स्वलीलया जगत्त्रातु माविर्भूतमजं विभुं राम रक्षां पठेत् प्राज्ञ पापग्निं सर्वकामदां शिरो मे राघव पातु फालं दशरथात्मज कौसल्येयौ दृशौ पातु विश्वामित्रप्रियः श्रुति ग्रानं पातु मकत्राता मुखं सौमित्रिवत्सल जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दित स्कन्दौ दिव्यायुधौ पातु भुजौ भग्नेशकार्मुकौ करौ सीतापति पातु हृदयं जामदग्न्यजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रय सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभु ऊरु रघुत्तमौ पातु रक्षः कुलविनाशकृत् जानुनी सेतुकृत् पातु जङ्गे दशमुखान्तक पादौ विभीषणश्रीदौ पातु रामोऽखिलं वपु एतां रामबलोपेतां रक्षां यः सुकृती पठेत् न चिरायु सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योमचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दति जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठशः धारयेत्तस्य करस्तात् सर्वसिद्धयः वज्रपञ्जरनामेदं यो रामकवचं स्मरेत् अव्याहताग्नौ सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यदा स्वप्ने राम रक्षामि मां हर तदा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकौ आरामः कल्पवृक्षाणां विरामः सकलापदाम् अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीक विशालाक्षौ क्षीरकृष्णाजिनाम्बरौ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारां दातारं सर्वसम्पदां तज्जनं यमदूतानां राम रामेति गर्जनं
रामो राजमनिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर श्रीराम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने।